सर्वे कार्येषु माधव ओं आचमनं पुनरिकाख्यं श्रीविष्णुमे नमः। श्रीविष्णुमे नमः। पवित्रं पवित्रवाः सर्वं वस्तागत विवाह पापं पापात्मा पापसंभव त्राहिमं कुण्डरी। ओं सर्वमंगल मांगल्ये वरन्नं वरदं शुभा नारायणी नमस्कृतं सर्वकर्माणि करयति। अभिविद्यार्थं सिद्धार्थं पूजितं जोसरा सर्पो सर्वविघ्न विनाशायो नाधिपतयो नमः। ओं भूरसि भूमिरस्य द्वितीयरसि विश्वस्य भुवनस्य धरित्री पृथिवीं च ओं पृथिवीं धनुमसि रूकमीयं वन्दनाथं ऋतुर्मुखीयं मृतः शिव नमः शिवाय नमः स्वाहाय नमः त्र्यम्बकं सुगन्धानि पुष्टिवर्धनं कृपारूकमीयं वन्दनाथं ऋतुर्मुखीयं मृतः।